ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्तरिन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं पर्वतशिवा विचाचलिः इन्द्रजिवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारय अभितिष्ठभृतं यतः अधरे सन्तु शत्रवः इन्द्रयुववृत्रः तिष्ठा सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु शुभलग्नमस्तु अयं मुहूर्तः शुभमुहूर्तोऽस्तु कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमोर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतो सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूर्भुवस्वरो ममोपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते अंघ्रियुगं स्मरामि करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ विघ्नेश्वर पूजां करिष्ये आदौ विघ्नेश्वर पूजां करिष्ये अपवस्पृश्य ओं गणानां त्वा गणपतिगुं हवामहे कविं कवीनां ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतुभिः सीदसादनं भूर्भुवस्वरों अस्मिन् बिम्बे महागणपतिं ध्यायामि महागणपतिम् आवाहयामि महागणपतये नमः। आसनार्थं रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि मधुपर्गस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि दिव्यमङ्गलवस्त्रोत्तरीयं समर्पयामि उपवीताभरणार्थे पुष्पाणि समर्पयामि दिव्यपरिमलसुगन्धगन्धां धारयामि गन्धस्योपरि हरिद्रामङ्गलकुङ्कुमचूर्णं समर्पयामि अक्षतान् समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि। ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लंबोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ विनायकाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ फालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ महागणपतये नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि दशाङ्गं गुग्गुलोधूपं सुगन्धं सुमनोहरम् आग्नेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। महागणपतये नमः। सुगन्धधूपम् आघ्रापयामि
सात्यं त्रिवर्ति संयुक्तं मन्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यतिमिरापहं महागणपतये नमः प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि भूर्भुवस्सुवः अमृते अमृतोद्भवे अमृतेश्वर अमृतवर्षण महागणपतये नमः नैवेद्यस्थाने अमृतं महानैवेद्यं निवेदयामि आचमनीयं समर्पयामि भूर्भुवस्सुवः फलसमायुक्तं नागवल्लिदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां महागणपतये नमः कर्पूरताम्बूलं समर्पयामि समस्तोपचारान् समर्पयामि ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्वलंबोधराय एकदंताय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः महागणपतये नमः मंगलमूर्तये नमः करिष्यमान श्री कार्तवीर्यार्जुन जप होम कर्मांगम कर्पूर नीराजनं दर्शयामि आचमनीयं समर्पयामि दिव्यमंगलरक्षां धारयामि ओं हर योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति महागणपतये नमः वेदोक्तमन्त्रपुष्पाञ्जलिं स्वर्णपुष्पाञ्जलिं च समर्पयामि अनया पूजया आराधित श्री महागणपतिः प्रीयताम् ओं तत्सत् ओं शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ओं ॐ भूर्भुवस्वरो ममोपात्त समस्त दुरिदक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादि षष्टिसंवत्सराणां मध्ये श्रीविलम्बनाम संवत्सरे उत्तरायणे शिशिरऋतौ मीनमासे कृष्णपक्षे अद्य द्वितीयायां शुभतिथौ वासरः वासरस्तो मंगल भृगुवासरयुक्तायां हस्तनक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण सकल विशेषेण विशिष्टायाम् अस्यां वर्तमानायां मंगल द्वितीयायां शुभतिथौ श्री परमेश्वर प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थं सर्वेषां महाजनानां सहकुटुम्बानां क्षेमस्थैर्य धैर्य शौर्य वीर्य विजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं सत्संतान सौभाग्य समृद्ध्यर्थं विशिष्य सर्वेषां महाजनानां श्री कार्तवीर्यार्जुन स्वामिनां परिपूर्ण प्रसाद सिद्ध्यर्थं श्री महाविष्णु सहस्रनाम पारायण पूर्वक श्री कार्तवीर्यार्जुन जप होम कर्तॄणाम्
8-piece Grand Kartavirya Fair Lab to recover lost wealth and control expenses. Vishnu Sahasranama, 1000 names of Lord Vishnu chanting. Om Shivagotrodbhavasya Purva Proshtabhata Nakshatre Gambara Sujarasya Srila Sri Dattatreya Svabhabaji Namadayasya Sravana Nakshatre Maharada Sujatayaha Vasanta Pillai Namyaha Udrashada Nakshatre Maharada Sujatayaha Haripriya Namyaha Purva Palguni Nakshatre Samvara Sujarasya Munish Namadayasya Aswini Nakshatre Meshara Sujatayaha Meenakshi Namyaha Anuradha Nakshatre Shanmuksundaram Namadayasya Anuradha Nakshatre Chandrasekhar Mishra Namadayasya Purva Bhadra Nakshatre Yudev Mishra Namyaha Yudesi Mishra Namyaha Swadi Nakshatre Shivnarayan Mishra Namadayasya Uttara Falguni Nakshatre Sham Narayan Mishra Namadayasya Anuradha Nakshatre Madhu Chandra Namyaha Anuradha Nakshatre Kiran Kumar Chadrigar Namadayasya Anuradha Nakshatre Rafael Constantino Varghese Lopez Portillo Namyaha Sravana Nakshatre Maria Francisca Lopez Portillo Namyaha D Varghese Namyaha Jyeshtha Nakshatre Rafael Varghese Prado Namyaha Purva Palguni Nakshatre Daniel Gumedo Munoz Namadayasya Anuradha Nakshatre Moyo Tam Namadayasya Anuradha Nakshatre Satyanarayan Namadayasya Anuradha Nakshatre Salasayanam Namadayasya Anuradha Nakshatre Brenda O'Connor Namadayasya Anuradha Nakshatre Santosh Gehari Namyaha Anuradha Nakshatre Moyu Tam Namyaha Anuradha Nakshatre Rajesh Nair Namadayasya Anuradha Nakshatre Nuria Taurus Kansa Namyaha Anuradha Nakshatre Santapuri Ranga Rao Namadayasya Uttarashada Nakshatre Jayasri Namadayasya Arudra Nakshatre Sunita Bhagyalakshmi Namyaha Arudra Nakshatre Sivaprakash Selladuri Namadayasya Arudra Nakshatre Kuldeep Ganga Prasad Namadayasya Aslesha Nakshatre Ravikumar Namadayasya Aslesha Nakshatre Praveen Deshmukh Namadayasya Aslesha Nakshatre Venkateshwari Shanmugam Namadayasya Aswini Nakshatre Dula Bhavar Namadayasya Aswini Nakshatre Barbara Gaplin Namadayasya Aswini Nakshatre Prasad Pole Namyaha Aswini Nakshatre Mukund Gesi Namyaha Aswini Nakshatre Jackie Pasik Namadayasya Aswini Nakshatre Meljori Didik Namadayasya Abubrani Nakshatre Rajesh Namadayasya Abubrani Nakshatre Pramod Kumar Singh Namadayasya Abubrani Nakshatre Anastasia Namyaha Abubrani Nakshatre Suchitra Arlen Moore Namadayasya Moola Nakshatre Yogendra James Alexander Namadayasya Uttara Falguni Nakshatre Wesley Campbell Curtis Namadayasya Abubrani Nakshatre Suchitra Lee Het Namadayasya Abubrani Nakshatre Himangshu Vikas Das Namadayasya Abubrani Nakshatre Natasha Belan Namadayasya Chitta Nakshatre Vishweswar Rao Vishwanatha Namyaha Chitta Nakshatre Sangeeta Singh Namadayasya Chitta Nakshatre Mantapak Venkata Jogi Janaki Suresh Namadayasya Chitta Nakshatre Susila Rani Kalimutta Namadayasya Chitta Nakshatre Lillian Haider Namadayasya Dhanishta Nakshatre Gajabiriam Sri Ramul Namyaha Dhanishta Nakshatre Bev Lazarus Namadayasya Dhanishta Nakshatre Jami Haro Namyaha Dhanishta Nakshatre Firoz Beg Namadayasya Dhanishta Nakshatre Sridhar Putula Namyaha Hasta Nakshatre Zagil Veliyu Namyaha Hasta Nakshatre Georgia Levensky Namyaha Dharma Nakshatre Vishwabharati Jagannathan Namadayasya Rohini Nakshatre Medha Rashibodhati Namyaha Jagannathan Namadayasya Dharma Nakshatre Bhairav Saran Ram Namadayasya Dharma Nakshatre V. Balakrishna Namadayasya Dharma Nakshatre Parthiban Namadayasya Dharma Nakshatre Siddharthan Pannir Namadayasya Dharma Nakshatre Kumar Trivedi Namadayasya Dharma Nakshatre Sachin Ahar Namadayasya Dharma Nakshatre Ruth Saunders Namadayasya Dharma Nakshatre John Haley Namyaha Dharma Nakshatre Danili Elturi Namyaha Jyeshtha Nakshatre Dharma Nakshatre Rishi Sharma Namyaha Jyeshtha Nakshatre Hitesh Shah Namyaha Jyeshtha Nakshatre Hui Li Namyaha Jyeshtha Nakshatre Yamuna Krishna Namadayasya Jyeshtha Nakshatre Arvind Joshi Namadayasya Jyeshtha Nakshatre Janal Kolan Beg Namadayasya Jyeshtha Nakshatre Radha Yer Namadayasya Jyeshtha Nakshatre Nilesh Kumar Misri Namyaha Kritika Nakshatre Rahivendra Pamaraju Namyaha Kritika Nakshatre Jagannathan Sarangapani Namadayasya Kritika Nakshatre Christian Takas Namadayasya Kritika Nakshatre Dr. Surendra Namyaha Kritika Nakshatre Susanna Grover Namadayasya Kritika Nakshatre Vijayeswari
राजारामन्नामधेयस्य कृत्तिकानक्षत्रे किङ्कमिन्स्के नाम्याः मकानक्षत्रे अर्चनापतक्नामधेयस्य मकानक्षत्रे मेयुषानाम्याः मकानक्षत्रे मरिया अलन्स्कोन्वानाम्याः मृगशिरो नक्षत्रे श्रीं ऐसलं नामधेयस्य मृगशिरो नक्षत्रे वेङ्कटनरेन्द्रनाथ नामधेयस्य मृगशिरो नक्षत्रे लक्ष्मीप्रभानाम्याः मृगशिरो नक्षत्रे राधा मर्गोत्नामधेयस्य मृगशिरो नक्षत्रे सूरी वेङ्कटराममोहन्नामधेयस्य मृगशिरो नक्षत्रे प्रभाकर जयपति नाम्याः मूलनक्षत्रे योगेन्द्रराज नामधेयस्य मूलनक्षत्रे उमादेवी नाम्याः मूलनक्षत्रे ह्योना एग्नेस् नामधेयस्य मूलनक्षत्रे ब्रेण्ड्रास् मेरडास् नामधेयस्य मूलनक्षत्रे चैकोक् चोङ्बी नाम्याः श्रवणनक्षत्रे चु एप्रिल् चुआ नाम्याः मूलनक्षत्रे प्रवीण प्रभु नामधेयस्य मूलनक्षत्रे पद्मा पुण्यस्वामी नामधेयस्य मूलनक्षत्रे भार्गव अट्मूरी नाम्याः मूलनक्षत्रे गंगाधर पुनर्वत् नामधेयस्य आश्लेषा नक्षत्रे अनिता पुनरावत् नामधेयस्य पुनर्वसु नक्षत्रे राजेश नामधेयस्य पुनर्वसु नक्षत्रे जैमी ली शरीफ नामधेयस्य पुनर्वसु नक्षत्रे उमामहेश्वर शर्मा नाम्याः पुनर्वसु नक्षत्रे सुंदरनाथ कृष्णमूर्ति नामधेयस्य पुनर्वसु नक्षत्रे झेरी मो हेमकर नामधेयस्य पुनर्वसु नक्षत्रे झेरी वुड्रफ नामधेयस्य पूर्वाषाढ़ नक्षत्रे निम्बराज रम्या नाम्याः पूर्वाषाढ़ नक्षत्रे जान बास्के नाम्याः पूर्वाषाढ़ नक्षत्रे भवानी शंकर नामधेयस्य पूर्वाषाढ़ नक्षत्रे श्रीकांत रामा नाम्याः पूर्वाषाढ़ नक्षत्रे प्रणय रेड्डी नाम्याः पूर्वाषाढ़ नक्षत्रे लिसा लोपस नामधेयस्य पूर्वाषाढ़ नक्षत्रे नागसूर्य प्रतिमा कुणमुल्ली नाम्याः पूर्वाषाढ़ नक्षत्रे समरेन्द्र नारायण नामधेयस्य पूर्वाषाढ़ नक्षत्रे निर्मल शर्मा नामधेयस्य अपभरणी नक्षत्रे इंदिरा शर्मा नाम्याः अपभरणी नक्षत्रे आनंद शर्मा नामधेयस्य उत्तर फल्गुनी नक्षत्रे गोपेश शर्मा नामधेयस्य पूर्वाषाढ़ नक्षत्रे जॉन डेविस नामधेयस्य पूर्वाषाढ़ नक्षत्रे कांस्टेंटिनो वर्गीस लोपस पोर्टिलो नाम्याः अश्विनी नक्षत्रे एल्टो वर्गीस लोपस पोर्टिलो नाम्याः पूर्वाषाढ़ नक्षत्रे लारा बैरन ओर्टिगा नाम्याः मका नक्षत्रे नोरा वर्जीना बेडिला कैंटसा नाम्याः पूर्वाभाद्रा नक्षत्रे राहुल शर्मा नामधेयस्य पूर्वाभाद्रा नक्षत्रे रिकार्डो मार्टिन नामधेयस्य पूर्वाभाद्रा नक्षत्रे स्वरूपा वेस्ट नामधेयस्य पूर्वाभाद्रा नक्षत्रे मैनपल्ली चंद्रशेखर नामधेयस्य पूर्वाभाद्रा नक्षत्रे सबेन गुर्मेरी नामधेयस्य पूर्वाभाद्रा नक्षत्रे अलेक्जेंड्रा ब्रिडबेल नामधेयस्य पूर्वाभाद्रा नक्षत्रे सिद्धा सुदर्शन मुनुस्वामी नामधेयस्य पूर्वफल्गुनी नक्षत्रे जुलिका वैली उस्मिन को नाम्याः पूर्वफल्गुनी नक्षत्रे हेंकी तनिया धनबज्जा नाम्याः पूर्वफल्गुनी नक्षत्रे इवाक्विक नामधेयस्य पूर्वफल्गुनी नक्षत्रे राकेश परवन्नल नामधेयस्य पूर्वफल्गुनी नक्षत्रे मनोज जैन नामधेयस्य पूर्वफल्गुनी नक्षत्रे सदाशिव बोर्गोनर नामधेयस्य पुष्यमी नक्षत्रे विनय विजय नामधेयस्य पुष्यमी नक्षत्रे अबरूपा चक्रवर्ती नामधेयस्य पुष्यमी नक्षत्रे सुरेश शेट्टी नामधेयस्य पुष्यमी नक्षत्रे संदीप पोकर्मा नाम्याः पुष्यमी नक्षत्रे राजू ककेरी नामधेयस्य पुष्यमी नक्षत्रे श्रीनिवासन तुर्ज्ञाना नाम्याः रेवती नक्षत्रे राकेश रेड्डी नामधेयस्य रेवती नक्षत्रे गणेश बी बालकृष्णन नामधेयस्य रेवती नक्षत्रे गैब्रिला सैंटा नाम्याः रेवती नक्षत्रे निशांत मेहता नाम्याः रोहिणी नक्षत्रे एडवर्ड फैजी नाम्याः रोहिणी नक्षत्रे उमांग शाह नाम्याः रोहिणी नक्षत्रे अमृतपाल सिंह नामधेयस्य अश्विनी नक्षत्रे चांदनी कौर राहुलवालिया नाम्याः रोहिणी नक्षत्रे विद्याधर नायडू नामधेयस्य रोहिणी नक्षत्रे मैकल रेणी नाम्याः रोहिणी नक्षत्रे विमलनाथन बालसुंदरम नामधेयस्य रोहिणी नक्षत्रे उमांग शाह नाम्याः शतभिषा नक्षत्रे मीनाक्षी कृष्णमूर्ति नामधेयस्य शतभिषा नक्षत्रे लयन महडो कलाम नामधेयस्य शतभिषा नक्षत्रे अनंत कुमार मणि नामधेयस्य शतभिषा नक्षत्रे केलिस डेविस नामधेयस्य शतभिषा नक्षत्रे राहुल कुलकर्णी नामधेयस्य शतभिषा नक्षत्रे रोहन हरित नामधेयस्य पुनर्वसु नक्षत्रे क्रेज़ी तेलीजा नाम्याः विशाखा नक्षत्रे हबीब हुसैन मोहम्मद यूसुफ नामधेयस्य पूर्वाभाद्रा नक्षत्रे
मरीना हनीम हबीब उज़ैन नामधेयस्य श्रवणनक्षत्रे निसा विरीणी विलल्वसो नाम्याः उत्तराषाढनक्षत्रे जानिया ज़ुमैरो विलल्वसो नाम्याः पुनर्वसु नक्षत्रे मरिया गुडुलोपो विलल्वसो नाम्याः पूर्वाषाढनक्षत्रे फिबिन डीजीएस विलल्वसो नाम्याः श्रवणनक्षत्रे नंदिता बासु नाम्याः श्रवणनक्षत्रे निर्मल गद्यानाम्याः श्रवणनक्षत्रे विष्णुचरण चुंको नाम्याः श्रवणनक्षत्रे जैस्ना जैक्लिक नामधेयस्य स्वातिनक्षत्रे संदीप तरोट नामधेयस्य स्वातिनक्षत्रे तनिकातलमरुणगिरि नामधेयस्य स्वातिनक्षत्रे स्वेहन चडिक नामधेयस्य स्वातिनक्षत्रे नमिता जस्वाल नामधेयस्य स्वातिनक्षत्रे रोहिणी रसपुत्रानाम्याः स्वातिनक्षत्रे रामकृष्णब्रह्मराजराव नाम्याः जन्मनक्षत्रे उमा ब्रह्मराजु नाम्याः स्वातिनक्षत्रे रिकिन पटेल नामधेयस्य स्वातिनक्षत्रे रुचि शर्मा नाम्याः स्वातिनक्षत्रे सुरोजित गोस्वामी निकर नामधेयस्य स्वातिनक्षत्रे होल में हेंग नामधेयस्य उत्तराषाढनक्षत्रे सौरो दास चौधरी नाम्याः उत्तराषाढनक्षत्रे गौर्या लवरित नामधेयस्य उत्तराषाढनक्षत्रे संदीप वेमुला नाम्याः उत्तराषाढनक्षत्रे श्रीरामुलु सेंगलवलाय रेड्डी नामधेयस्य उत्तराषाढनक्षत्रे लेब्रा ब्रिड्वेल नामधेयस्य उत्तराषाढनक्षत्रे जीवत्नं सुंदरा नाम्याः उत्तराभाद्रनक्षत्रे दक्षा देवीराय नाम्याः उत्तराभाद्रनक्षत्रे रामेश्वर सरधा नाम्याः उत्तराभाद्रनक्षत्रे अविन रामलेरी नाम्याः उत्तराभाद्रनक्षत्रे वलोरी सैंडस नामधेयस्य उत्तराभाद्रनक्षत्रे वेंकटेश्वर रामशेट्टी नामधेयस्य अश्विनी नक्षत्रे विद्याराणी नाम्याः अपभरणी नक्षत्रे लिखित राणा गोविंद नामधेयस्य अश्विनी नक्षत्रे रामशेट्टी श्रीनिवास नामधेयस्य उत्तरफल्गुनी नक्षत्रे अंके यूफिंग नामधेयस्य उत्तरफल्गुनी नक्षत्रे रमेश बाबू रामचंद्रन नामधेयस्य उत्तरफल्गुनी नक्षत्रे विजयलक्ष्मी लर्गन नामधेयस्य उत्तरफल्गुनी नक्षत्रे वेंकटसाई किरण समुद्राला नाम्याः आरुद्रा नक्षत्रे श्रीलेखा समुद्राला नाम्याः विशाखा नक्षत्रे सुधीर कन्वरित नामधेयस्य विशाखा नक्षत्रे श्याममूर्ति नामधेयस्य पूर्वाभाद्रा नक्षत्रे राममूर्ति नामधेयस्य पुनर्वसु नक्षत्रे चित्ता नक्षत्रे जयलक्ष्मी मूर्ति नाम्याः पुनर्वसु नक्षत्रे वनिश्री दत्तमूर्ति नामधेयस्य विशाखा नक्षत्रे अलबाल वेंकटकृष्णारेड्डी नाम्याः विशाखा नक्षत्रे अलेक्जेंडर बिल्याको नामधेयस्य जन्मनक्षत्रे शुभांगी अमेया नायर नामधेयस्य रोहिणी नक्षत्रे उमेश पोल नामधेयस्य रेवती नक्षत्रे रवीन्द्रनाथ कस्तूरी नाम्याः पुनर्वसु नक्षत्रे टोनी लोफनबर्ग नामधेयस्य धनिष्ठा नक्षत्रे रूपा बी राजन नामधेयस्य अनुराधा नक्षत्रे लक्ष्मी श्रीनिवास सुरेश चंद्रा नाम्याः हस्तनक्षत्रे विजय गणेश कुडिपाका नाम्याः फ्रांसिस्का गैजिया तेरेसा ओब्रेन नामधेयस्य आवयोः यजमानयोः सह कुटुम्बयोः सभ्रातृकयोः साश्रित बन्धुमित्र परिवारकवर्गयोश्च सर्वेषां सह कुटुम्बानां क्षेमस्थैर्य धैर्यशौर्य वीर्य विजयाजुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थं इष्टकाम्यार्थसिद्ध्यर्थं सत्सन्तानसौभाग्यसमृद्ध्यर्थं समस्तदुरितोपशान्त्यर्थं पुत्रपौत्र धनधान्य अनवच्छिन्न सन्ततिवृद्धि स्थिरलक्ष्मी कीर्तिलाभ शत्रुमृत्युपराजयादिशतभीष्टदा सिद्ध्यर्थम् अप्राप्तलक्ष्म्याः प्राप्त्यर्थं प्राप्तमहालक्ष्म्याः चिरकालसंरक्षणार्थं लोकेव सभायां यशोविजयप्राप्त्यर्थं विशिष्य सर्वेषां महाजनानां व्यापारमार्गे उद्योगमार्गे कार्यालयमार्गे गृहविक्रयमार्गे च स्थलविक्रयमार्गे च सकलविध राजकीयविषयाणां च सर्वेषां महाजनानां कृतवीरसुतो राजा सहस्रभुजमण्डनः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते इति मन्त्रोक्तप्रकारेण नष्टद्रव्यं सर्वं लाभकरत्वसिद्ध्यर्थं सर्वेषां महाजनानां
व्यापार मार्गे बहुधनलाभ सिद्ध्यर्थम कोटि कोटि लाभानुग्रह सिद्ध्यर्थम नष्टद्रव्यं सर्वं लाभकरत्व प्राप्त्यर्थम श्री कार्तवीर्यार्जुन प्रसाद सिद्ध्यर्थम महाविष्णुरूपेण कार्तवीर्यार्जुन प्रसादेन सर्वेषां महाजनानां सकलविध सौजन्य सौलभ्य सौमुख्य सौश्रिय सौशील्य संतोष सौख्य सुखलाभ सिद्ध्यर्थम धनकनक वस्त्वाभरण कनकरत्न माणिक्य मकुटादि अष्टैश्वर्य साम्राज्य फल सिद्ध्यर्थम येभिः वेद पंडितैः सह अन्योन्य साहाय्येन कल्पोक्त प्रकारेण श्री विष्णु सहस्रनामार्चना पूर्वक श्री कार्तवीर्यार्जुन जप होम कर्म करिष्ये श्री विष्णु सहस्रनाम अर्चना पूर्वक श्री कार्तवीर्यार्जुन जप होम महामंत्र कर्म करिष्ये अपवस्पृश्य ओम गणानां त्वा गणपतिगुं हवामहे ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः श्रीरसादनम् अस्मात् बिम्बात् सम्पूजितं महागणपतिं यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च ओम ब्रह्मजज्ञानं प्रथमं मुरस्तात् विषेमतस्सुरुचो वेनावः नागे सुवर्णमपयत्पतन्तकं हृदा वेनन्तोऽभ्यचक्षुदत्वा हिरण्यपक्षं वरुणस्य धोतं यमस्य जौनोषकलं भरण्यम् आप्याय समेतते विशुद्धस्व मृष्टियं वावादशङ्कथे यो रुद्रो अग्नवजोऽप्सेवोषधीषजो रुद्रो विश्वा भुवना भवेश तस्मै नमोऽस्तु इदं विश्वविदक्रमे त्रेधानजथे पदं समूढमस्य पागुं सुरे इंद्रं विश्वाभिवृधान् समुद्रविजसङ्गिरः सीदमगुं रथीनां वाजानागुं सत्पतिं पतिं भोर्भवस्सुवः आपो वायुदगुं सर्वं विश्वाभूतान्यावः प्राणावावः पशवापोन् अमृतमापः सम्राडापो विराडापस्तराडापश्चन्दागस्यापो यजोगस्यापः सत्यमापः सर्वा देवता आपो भोर्भवस्सुवरापवो अपः प्रणयति श्रद्धावापः श्रद्धामेवारभ्य प्रणीय प्रचलति यज्ञो वापः यज्ञमेवारभ्य प्रणीय प्रचलति वज्रो वापः वज्रमेव भ्रातृभ्यः प्रहृत्य प्रणीय प्रचलति आपो वै रक्षोऽग्निः रक्षसां वहति आपो वै देवानां प्रियन्धामा देवानामेव प्रियन्धाम प्रणीय प्रचलति आपो वै सर्वा देवताः देवता एवारभ्य प्रणीय प्रचलति आपो वै शान्ताः शान्ताभिरेवास्य शुजगुं समजति देवो वस्तुवितोत्पुनातो अच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स हि रत्नानुदासुषे सुवाजुषविदा भगः तं भागं चित्रमीमहे कोर्चाग्रैराक्षसान् घोरान् सिन्धिकर्मविघातिनः तामर्पयामि कुम्भेऽस्मिन् साफल्यं गुरुकर्मणि दक्षिणादिसमुद्भूता शाखायाः पल्लवत्वजः युष्मान् कुम्भे सर्पयामि सर्वदोषापुनुत्तजे नारिकेलसमुद्भूततृणेत्रहरसंविदा सर्वे समुद्रा सलिलस्तीर्था जनता हृदाः आयान्तु देवपूजार्थं दुरिदक्षयकारकाः इमं मे वरुणश्रुजीहवमद्या च मृडया कामवश्यराजके तत्त्वायामि ब्रह्मणा वन्दमानसुदाशास्ते दमानो हविर्भिः अहेडमानो वरुणेह बोधिरशकं समानो आजुप्रमोषीः भूर्भुवस्वरोम् अस्मिन् कुम्भे अस्यां प्रतिमायां सकलतीर्थाधिपतिं श्रीवरुणं ध्यायामि श्रीवरुणम् आवाहयामि वरुणाय नमः वरुणस्य इदमासनं सकलाराधनैः स्ववर्चितम् ॐ कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते तद्विष्णोः परमं पदकं सदा पश्यन्ति शूरयः तद्विप्रासो विपन्यवो जाग्रवागं शस्तमिन्धते विष्णोर्यत्परमं पदं विष्णोर्नुकं वीर्याणि प्रवोचन् यः पार्थिवान् विममेरजागं सुजो दुत्तरगं हृदस्थं विचक्रबाणस्त्रेधोरगायो विष्णोर्राटपसु विष्णो पृष्ठवसु विष्णोष्ण्यप्रेस्थो विष्णोस्योरसु विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा
नारायणाय विद्महे वासुदेवाय धीमहि भूर्भुवस्वरोमस्मिन् कुम्भे अस्यां प्रतिमायां सर्वेषां महाजनानां सङ्कल्पित प्रकारेण नष्टद्रव्यं सर्वं लाभकरत्वसिद्धिकरदेवतां महाविष्णुरूपिणं कृतवीरं श्रीकार्तवीर्यार्जुनस्वामिनं ध्यायामि श्रीकार्तवीर्यार्जुनस्वामिनम् आवाहयामि आवाहित श्रीमहाविष्णुसहित कार्तवीर्यार्जुनस्वामिनां प्राणप्रतिष्ठा महामन्त्रस्य ब्रह्मविष्णुमहेश्वरार्षयः ऋग्यजुस्सामाथर्वाणि छन्दांसि सकलजगत्सृष्टिस्थितिसंहारकारिणी प्राणशक्तिपरा देवता आं बीजं ह्रीं शक्तिः क्रों कीलकम् आवाहित श्रीकार्तवीर्यार्जुनस्वामिनां प्राणप्रतिष्ठार्थे जपे विनियोगः आं अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः क्रों नमः आं अनामिकाभ्यां नमः ह्रीं कनिष्ठिकाभ्यां नमः क्रों करतलकरपृष्ठाभ्यां नमः आं हृदयाय नमः ह्रीं शिरसे स्वाहा क्रों शिखायै वषट् आं कवचाय हुं ह्रीं नेत्रत्रयाय वौषट् क्रोमस्त्राय भट् भूर्भुवस्वरोऽभिजिदिग्बन्धः ध्यानं रक्ताम्बोधिस्थपोदोल्लसितारुणसरोजाधिरूढाकराब्जैः पाशं गोदण्डमिक्षोद्भवबलिगुणमभ्यङ्कुशं पञ्चबाणान् बिभ्राणासृक्कपालं तृणेन रथिता पीनवक्षोरुहाढ्या देवी बालार्कवर्णाभवतु सुखकरी आं ह्रीं क्रों क्रों ह्रीं आं यरलवशषसहों हंससोहंसोहं हंसा आवाहित श्रीकार्तवीर्यार्जुनस्वामिनां प्राणाः यः प्राणाः जीवः यः स्थितः सर्वेन्द्रियाणि वाङ्मनश्चक्षुश्रोत्रजिह्वाघ्राणप्राणापानो समानाः सप्राणाः यहैवागत्या अस्मिन् कुम्भे अस्मिन् बिम्बे च सुखं चिरं तिष्ठन्तु स्वाहा सोनीधे पुनरस्मादु चक्रप्राणमिह नोधेः भोगं याक्पश्येव सूर्यवत्सरं तमुदे मृळयान स्वस्ति प्राणान् प्रतिष्ठापयामि ॐ भूः प्राणान् प्रतिष्ठापयामि ॐ भुवः प्राणान् प्रतिष्ठापयामि ॐ सुवः प्राणान् प्रतिष्ठापयामि ॐ भूर्भुवस्सुवः प्राणान् प्रतिष्ठापयामि श्रीकार्तवीर्यार्जुनस्वामिने नमः प्राणप्रतिष्ठापनकाले यथावशिष्टं काश्मीरफलमेकं निवेदयामि आचमनीयं समर्पयामि आवाहितो भव स्थापितो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव सुप्रीतो भव सुप्रसन्नो भव सुमुखो भव वरदो भव प्रसीदत प्रसीदत स्वामिनः सर्वजगन्नाथा यावत्तोजावसानकं तावत्त्वं प्रीतिभावेन कुम्भेऽस्मिन् सन्निधिं कुरु प्राणान् प्रतिष्ठापयामि ॐ कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते श्रीकार्तवीर्यार्जुनस्वामिने नमः नारायणाय विद्महे वासुदेवाय धीमहि आसनार्थं रत्नसिंहासनं समर्पयामि कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः श्रीकार्तवीर्यार्जुनस्वामिने नमः पादयोः पाद्यं समर्पयामि कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते नारायणाय विद्महे वासुदेवाय धीमहि श्रीकार्तवीर्यार्जुनस्वामिने नमः अर्घ्यं समर्पयामि कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम नारायणाय विद्महे वासुदेवाय धीमहि श्रीकार्तवीर्यार्जुनस्वामिने नमः आचमनीयं समर्पयामि कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् श्रीकार्तवीर्यार्जुनस्वामिने नमः मधुवर्गस्नानं समर्पयामि कृतवीरसुतो राजा सहस्रभुजमण्डलः
अवतीर्णो हरः साक्षात् पालयेत् सकलं मम श्रीनारायणाय विद्महे वासुदेवाय धीमहि श्रीकार्तवीर्यार्जुनस्वामिने नमः स्नानं समर्पयामि आचमनीयं समर्पयामि कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते श्रीकार्तवीर्यार्जुनस्वामिने नमः दिव्यमङ्गलवस्त्रोत्तरीयं समर्पयामि कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् श्रीकार्तवीर्यार्जुनस्वामिने नमः उपवीताभरणार्थे पुष्पाणि समर्पयामि कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् श्रीकार्तवीर्यार्जुनस्वामिने नमः गन्धकुङ्कुमाक्षतान् समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि ॐ वरुणाय नमः ॐ ऋतेजसे नमः ॐ सुरोपिने नमः ॐ अपाम्पतये नमः ॐ मकरवाहनाय नमः ॐ जलाधिपतये नमः ॐ पाशहस्ताय नमः ॐ तीर्थराजाय नमः ॐ श्वेतच्छत्रधराय नमः ओम अनर्घमणिभूषणाय नमः ओम यातसाम्पतये नमः ओम वायुनिरतिमध्यस्थाय नमः ओम वाल्मीकिदाताय नमः ओम मुनिपुङ्गवाय नमः ओम पर्जन्यमूर्तये नमः ओम वरुणमूर्तये नमः नानाविधपत्रपुष्पाणि समर्पयामि। श्री विष्णु सहस्रनामं ओम अच्युताय नमः ओम अनंताय नमः ओम गोविंदाय नमः ओम केशवे नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम मधोक्षदाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः नानाविधपत्रपुष्पाणि समर्पयामि। ओम विश्वस्मै नमः ओम षट्काराय नमः ओम भूतकृते नमः ओम भावाय नमः ओम भूतभावनाय नमः ओम परमात्मने नमः ओम अव्ययाय नमः ओम साक्षिणे नमः ओम अक्षराय नमः ओम योगविदान्नेत्रे नमः ओम नारसिंहवपुषे नमः ओम केशवाय नमः ओम सर्वस्मै नमः ओम शिवाय नमः ओम भूतादये नमः ओम संभवाय नमः भावनाय नमः भद्रे नमः भवाय नमः ओम प्रभवे नमः ईश्वराय नमः ओम स्वयंभुवे नमः भवे नमः आदित्याय नमः पुष्कराक्षाय नमः महास्वनाय नमः अनादिनिधनाय नमः ओम धात्रे नमः ओम विधात्रे नमः ओम धातुरुत्तमाय नमः प्रमेयाय नमः ओम ऋषिकेशाय नमः पद्मनाभाय नमः ओम अमरप्रभवे नमः विश्वकर्मणे नमः ओम मनवे नमः श्रे नमः ओम स्थविष्ठाय नमः कविराय ध्रुवाय नमः ओम अग्रास्याय नमः शाश्वताय नमः ओम कृष्णाय नमः हिताक्षाय नमः ओम प्रदर्दनाय नमः प्रभूताय नमः ओम ऋकगुब्धाम्ने नमः पवित्राय नमः ओम मंगलाय परस्मै नमः ईशानाय नमः ओम प्राणदाय नमः प्राणाय नमः
ఓం జ్యేష్ఠాయ నమః ఓం శ్రేష్ఠాయ నమః ఓం ప్రజాపతయే నమః హిరణ్యగర్భాయ నమః ఓం భూగర్భాయ నమః మాఘవాయ నమః ఓం మధుసూదనాయ నమః ఈశ్వరాయ నమః విక్రమినే నమః హన్మినే నమః మేధావినే నమః విక్రమాయ నమః ఓం క్రమాయ నమః మనుత్తమాయ నమః దురాధర్షాయ నమః కృతజ్ఞాయ నమః ఓం కృతయే నమః ఆత్మవేతే నమః ఓం సురేశ్వరాయ నమః శరణాయ నమః శర్మనే నమః ఈశ్వరేతసే నమః ఓం ప్రజాభవాయ నమః హే నమః ఓం సంవత్సరాయ నమః యాలాయ నమః ఓం ప్రత్యయాయ నమః సర్వదర్శనాయ నమః ఓం అజాయ నమః సర్వేశ్వరాయ నమః సిద్ధాయ నమః సిద్ధయే నమః ఓం సర్వాదయే నమః అచ్యుతాయ నమః ఓం శాకపయే నమః మేయాత్మనే నమః ఓం సర్వయోగ వినిశ్రుతాయ నమః వసవే నమః ఓం వసుమనసే నమః సత్యాయ నమః ఓం సమాత్మనే నమః సమితాయ నమః ఓం సమ్మాయ నమః మోహాయ నమః ఓం పుండరీకాక్షాయ నమః కర్మణే నమః ఓం విశాఖృతయే నమః రుద్రాయ నమః ఓం బహుశిరసే నమః భవే నమః ఓం విశ్వయోనజే నమః ఈశ్వరే నమః ఓం అమృతాయ నమః శాశ్వతస్థానవే నమః ఓం అరారోహాయ నమః మహానతసే నమః ఓం సర్వగాయ నమః సర్వవిత్తమాయ నమః ఓం ఈశ్వరక్షే నమః జనార్దనాయ నమః వేదాయ నమః వేదవిదే నమః ఓం అవ్యంగాయ నమః వేదాంగాయ నమః ఓం కవయే నమః కవయే నమః ఓం లోకాధ్యక్షాయ నమః సురాధ్యక్షాయ నమః ఓం ధర్మాధ్యక్షాయ నమః గీతాగృతాయ నమః ఓం చతురాత్మనే నమః చతుర్భుజాయ నమః ఓం చతుర్దంష్ట్రాయ నమః చతుర్భుజాయ నమః ఓం చతుర్భ్రాజిష్టవే నమః భోజనాథాయ నమః ఓం భోక్త్రే నమః విష్ణవే నమః ఓం జగదాదిజాయ నమః అనఘాయ నమః విజయాయ నమః చేత్రే నమః విశ్వయోనజే నమః చతుర్వసవే నమః ఉపేంద్రాయ నమః నాథాయ నమః ఓం రాంశవే నమః మోఘాయ నమః ఓం శుచయే నమః మూర్తిదాయ నమః మదీంద్రియాయ నమః విగ్రహాయ నమః ఓం భర్గాయ నమః ఆత్మనే నమః ఓం నియమాయ నమః యమాయ నమః ఓం వేద్యాయ నమః ఓం వైద్యాయ నమః ఓం సదాయోగినే నమః వీరఘ్నే నమః ఓం మాధవాయ నమః మాధవే నమః ఓం అతీంద్రియాయ నమః మహామాయాయ నమః ఓం మహోత్సాహాయ నమః ఓం మహాబలాయ నమః ఓం మహాబుధాయ నమః మహావీరాయ నమః ఓం మహాశక్తయే నమః మహాశ్రియే నమః ఓం అనిర్దేశ్య వపుషే నమః ఓం శ్రీమతే నమః ఓం అమేయాత్మనే నమః మహాకృష్ణే నమః ఓం మహేశ్వాసాయ నమః శ్రీభద్రే నమః ఓం శ్రీనివాసాయ నమః సదాంతరే నమః ఓం అనిరుద్ధాయ నమః సురానందాయ నమః ఓం గోవిందాయ నమః హృదయే నమః ఓం మరీచయే నమః నమనాయ నమః ఓం హంసాయ నమః సుపర్ణాయ నమః ఓం భుజగోత్తమాయ నమః నమః ఓం సుతపసే నమః పద్మనాభాయ నమః ఓం ప్రజాపతయే నమః వృద్ధే నమః సర్వదృశే నమః సింహాయ నమః ఓం సింహాయ నమః ధీమతే నమః ఓం సంధిమతే నమః వీరాయ నమః అజాయ నమః దర్శనాయ నమః శాస్త్రే నమః సదాంతే నమః సురారిఘ్నే నమః గురవే నమః ఓం గురుతమాయ నమః రామ్నే నమః ఓం సత్యాయ నమః పరాక్రమాయ నమః నిమిషాయ నమః నిమిషాయ నమః ఓం స్రగ్వినే నమః వాచస్పతయే ఓం ఉదారదయే నమః కరుణ్యే నమః ఓం గ్రామణ్యే నమః శ్రీమతే నమః ఓం న్యాయాయ నమః నేత్రే నమః ఓం సమీరణాయ నమః సహస్రబుద్ధే నమః ఓం విశ్వాత్మనే నమః సహస్రాక్షాయ నమః ఓం సహస్రపదే నమః ఆవర్తనాయ నమః ఓం నివృత్తాత్మనే నమః నమః సంప్రవర్ధనాయ నమః సమర్థకాయ నమః ఓం వంఢయే నమః నీలాయ నమః ఓం ధరణీధరాయ నమః సుప్రదాయ నమః ఓం ప్రసన్నాత్మనే నమః విశ్వకృతే నమః ఓం విశ్వభుజే నమః విభవే నమః ఓం సత్కర్త్రే నమః కృతాయ నమః ఓం మాధవాయ నమః జాహ్నవే నమః ఓం నారాయణాయ నమః నరాయ నమః ఓం అసంఖ్యేయాయ నమః ఆత్మనే నమః ఓం అశిష్టాయ నమః శిష్టకృతే నమః ఓం శుచజే నమః సిద్ధార్థాయ నమః ఓం సిద్ధసంకల్పాయ నమః సిద్ధాయ నమః ఓం సిద్ధసాధనాయ నమః శాహినే నమః ఓం వృషభాయ నమః విశ్వవే నమః ఓం వృషపర్వణే నమః సోదరాయ నమః ఓం వర్ధనాయ నమః
వనమానాయ నమః ఓం వివిక్తాయ నమః విసారాయ నమః ఓం సుభుజాయ నమః రుద్రాయ నమః ఓం వాగ్మినే నమః మహేంద్రాయ నమః ఓం మహేంద్రాయ నమః సుదాయ నమః ఓం వసవే నమః ఏకరూపాయ నమః ఓం బృహద్రూపాయ నమః వివిష్టాయ నమః ఓం అంబికాయ నమః ఓం ఓజస్తేజోద్యుధిధరాయ నమః ప్రకాశాత్మనే నమః రావణాయ నమః ఓం వృద్ధాయ నమః ఓం మంత్రాయ నమః రాంశవే నమః ఓం భాస్కరద్యుతయే నమః రాం శుద్ధవాయ నమః ఓం భానవే నమః చంద్రాయ నమః ఓం సురేశ్వరాయ నమః భూధరాయ నమః ఓం జగతహేతవే నమః ధర్మపరాక్రమాయ నమః భూతభవ్యభవన్నాథాయ నమః పవనాయ నమః ఓం పావనాయ నమః కామాగ్నే నమః రామకృతే నమః ఓం కాంతాయ నమః కామాయ నమః ఓం కామంతాయ నమః ప్రభవే నమః వివాదికృతే నమః కాంతాయ నమః ఓం నీకమాయాయ నమః మహాశనయ నమః ఓం అదృశ్యాయ నమః రూపాయ నమః ఓం సహస్రజితే నమః అనంతజితే నమః ఓం ఇష్టాయ నమః విశిష్టాయ నమః ఓం శిష్టేష్టాయ నమః సింగినే నమః ఓం నహుషాయ నమః పురుషాయ నమః ఓం క్రోధఘ్నే నమః క్రోధకృతే నమః ఓం విశ్వబాహవే నమః శ్రీధరాయ నమః ఓం అచ్యుతాయ నమః అచ్యుతాయ నమః ఓం వాసవానుజాయ నమః ప్రాణాయ నమః ఓం ప్రాణదాయ నమః వాసవానుజాయ నమః ఓం అపాం నిధజే నమః ఇష్టానాయ నమః ఓం అప్రమత్తాయ నమః స్థితాయ నమః స్కందాయ నమః స్కందధరాయ నమః ఓం ధుర్యాయ నమః వరదాయ నమః ఓం వాయువాహనాయ నమః వాసుదేవాయ నమః ఓం బృహద్భానవే నమః ఆదిదేవాయ నమః ఓం అశోకాయ నమః ఓం తారణాయ నమః ఓం శూరాయ నమః పూరయే నమః ఓం జనేశ్వరాయ నమః అనుకూలాయ నమః ఓం అనుకూలాయ నమః శాతవర్తాయ నమః ఓం పద్మినే నమః వీక్షణాయ నమః ఓం పద్మనాభాయ నమః అరవిందాయ నమః ఓం పద్మగర్భాయ నమః శ్రీరకృతే నమః ఓం మహర్ధయే నమః దాయ నమః ఓం వృద్ధాత్మనే నమః మహాక్షాయ నమః ఓం మృద్భుజాయ నమః మధులాయ నమః ఓం శరభాయ నమః భీమాయ నమః ఓం సమయజ్ఞాయ నమః విర్హరయే నమః ఓం సర్వలక్షణలక్షణాయ నమః లక్ష్మీవతే నమః ఓం సమితింజయాయ నమః ఈశ్వరాయ నమః ఓం రోహితాయ నమః మార్గాయ నమః ఓం హేతవే నమః దామోదరాయ నమః ఓం సహాయ నమః మహీధరాయ నమః ఓం మహాభాగాయ నమః వేగవతే నమః ఓం అమితాశనాయ నమః ఉద్ధవాయ నమః ఓం క్షోభనాయ నమః దేవాయ నమః ఓం శ్రీగర్భాయ నమః పరమేశ్వరాయ నమః ఓం కరణాయ నమః ఓం కారణాయ నమః ఓం కర్త్రే నమః ఓం వికర్త్రే నమః ఓం గహనాయ నమః ఓం గుహాయ నమః ఓం వ్యవసాయాయ నమః నివస్థానాయ నమః ఓం సంస్థానాయ నమః స్థానదాయ నమః ఓం ధ్రువాయ నమః పరాధరే నమః ఓం పరమస్పష్టాయ నమః తుష్టాయ నమః ఓం పుష్టాయ నమః సుభేక్షణాయ నమః ఓం రామాయ నమః విరామాయ నమః ఓం విరజాయ నమః మార్గాయ నమః ఓం నేజాయ నమః జయాయ నమః ఓం అనయాయ నమః వీరాయ నమః ఓం శక్తిమతాం శ్రేష్ఠాయై నమః ధర్మాయ నమః ఓం ధర్మ విదుత్తమాయై నమః వైకుంఠాయ నమః ఓం పురుషాయై నమః ప్రాణాయ నమః ఓం పృథవే నమః ప్రాణదాయ నమః ఓం హిరణ్యగర్భాయై నమః శుద్ధాయ నమః ఓం వ్యాప్తాయై నమః వాయవే నమః ఓం అధోక్షజాయై నమః తవే నమః ఓం సుదర్శనాయై నమః కాలాయ నమః ఓం పరమేష్ఠినే నమః పరిగ్రహాయ నమః ఓం ఉగ్రాయ నమః సంవత్సరాయ నమః ఓం దక్షాయ నమః ఓం విశ్రామాయ నమః ఓం విశ్వదక్షిణాయ నమః విస్తారాయ నమః ఓం స్థావరాయ నమః ప్రమాణాయ నమః ఓం బీజవ్యయాయ నమః యాయ నమః ఓం అనర్థాయ నమః మహాకోశాయ నమః ఓం మహాభోగాయ నమః మహాధనాయ నమః ఓం అనిర్విన్నాయ నమః విష్టాయ నమః ఓం అభువే నమః ధర్మయూయాయ నమః ఓం ధర్మ మహామఖాయ నమః నమః ఓం నక్షత్రిణే నమః క్షమాయ నమః ఓం క్షామాయ నమః సమీహనాయ నమః ఓం యజ్ఞాయ నమః ఈశ్యాయ నమః ఓం సమీహనాయ నమః హేజ్యాయ నమః ఓం ఇజ్యాయ నమః తవే నమః ఓం సత్రవే
नमः पुत्रात्मने नमः ॐ सर्वदर्शिने नमः ॐ विमुक्तात्मने नमः ॐ सर्वज्ञाय नमः ॐ ज्ञानमुत्तमाय नमः ॐ सव्रताय नमः ॐ समुखाय नमः ॐ सूक्ष्माय नमः ॐ नमः ॐ सुखदाय नमः हृदये नमः ॐ मनोहराय नमः ॐ नमः ॐ वीरबाहवे नमः कारणाय नमः ॐ स्वापनाय नमः ॐ नमः ॐ नैककर्मकृते नमः कारणाय नमः ॐ वत्सलाय नमः हृदये नमः ॐ रत्नगर्भाय नमः गणेश्वराय नमः ॐ धर्मयुपे नमः धर्मकृते नमः ॐ धर्मिणे नमः ते नमः ॐ अक्षराय नमः ॐ क्षराय नमः ॐ अविज्ञात्रे नमः संसवे नमः ॐ विधात्रे नमः लक्षणाय नमः ॐ विधात्रे नमः तस्थाय नमः ॐ स्थावरस्थानवे नमः भूतभवेश्वराय नमः ॐ आदिदेवाय नमः महादेवाय नमः ॐ श्रीदेवाय नमः देवेशाय नमः ॐ उत्तराय नमः गोत्रे नमः ॐ गोविन्दरूपाय नमः ज्ञानगणे नमः ॐ ज्ञानगम्याय नमः पुरातनाय नमः ॐ शरीरभूतभृते नमः होत्रे नमः ॐ कपीन्द्राय नमः भूरिदक्षिणाय नमः ॐ सोमपाय नमः मूर्धनाय नमः ॐ सोमाय नमः भूरिजे नमः ॐ पूर्जिते नमः पुरुषोत्तमाय नमः ॐ विनयाय नमः जयाय नमः ॐ सत्यसन्धाय नमः दाशास्त्राय नमः ॐ सात्वतां श्रेष्ठाय नमः जीवाय नमः ॐ विनयिता साक्षिणे नमः मुकुन्दाय नमः ॐ अमितविक्रमाय नमः भोनिधये नमः ॐ अनन्तात्मने नमः महोदक्षिणाय नमः ॐ अनन्तकाय नमः अजाय नमः ॐ सर्वमाव्ययाय नमः समार्थाय नमः ॐ चिदामित्राय नमः मंगलाय नमः ॐ आनन्दाय नमः नाय नमः ॐ गन्धर्पवासाय नमः ॐ त्रिविक्रमाय नमः ॐ कृतज्ञाय नमः मेदिनी पतये नमः ॐ त्रिपदाय नमः ॐ महाशङ्काय नमः नमः ॐ महावराहाय नमः गोविन्दाय नमः ॐ सुषेणाय नमः काङ्गदिने नमः ॐ गुह्याय नमः वीराय नमः ॐ गहनाय नमः ताय नमः ॐ चक्रगदाधराय नमः एतसे नमः ॐ सङ्गाय नमः ताय नमः ॐ सङ्कर्षणाच्युताय नमः नाय नमः ॐ वरुणाय नमः संकर्षणाच्युताय नमः ॐ वारुणाय नमः नमः ॐ पुष्कराक्षाय नमः मनसे नमः ॐ भगवते नमः गग्धे नमः ॐ आनन्दिने नमः वनमालिने नमः ॐ हलायुधाय नमः आदित्याय नमः ॐ ज्योतिरादित्याय नमः ॐ गतिसत्तमाय नमः नमे नमः ॐ खण्डवर्षवे नमः अरुणाय नमः ॐ द्रविणप्रदाय नमः ॐ सर्वज्ञासाय नमः ॐ त्रिशाम्ने नमः ॐ सामगानप्रियाय नमः ॐ भेषजाय नमः ॐ वेश्याय नमः ॐ सन्न्यासकृते नमः ॐ शान्तादिनाथाय नमः ॐ शान्त्यै नमः ॐ शुभाङ्गाय नमः ॐ श्रष्टे नमः ॐ कुशलाय नमः ॐ गोपतये नमः ॐ वृषभाक्षाय नमः ॐ अनिवर्तिने नमः ॐ संक्षेत्रे नमः ॐ श्रं श्रीवत्सवक्षसे नमः ॐ क्षेमकृते नमः ॐ श्रीवासाय नमः ॐ श्रीपतये नमः ॐ श्रीदाय नमः ॐ श्रीनिवासाय नमः ॐ श्रीविभावनाय नमः ॐ श्रीकराय नमः ॐ श्रीमते नमः ॐ लोकत्रयाश्रयाय नमः ॐ संगाय नमः ॐ सदावर्तिने नमः ॐ ज्योतिर्गणेश्वराय नमः ॐ
ఓం దివస్పృశే నమః ధ్యేయాత్మనే నమః ఓం సత్కీర్తయే నమః ఓం వదర్వదశ్చక్షుషే నమః ఈశాయ నమః ఓం సాశదస్థితాయ నమః ఈశాయ నమః ఓం భూషణాయ నమః ఈశే నమః ఓం అశోకాయ నమః నాశనాయ నమః ఓం అర్చిష్మతే నమః ఈశాయ నమః ఓం కుంభాయ నమః ఆత్మనే నమః ఓం త్రిధామ్నే నమః ఈశాయ నమః ఓం అప్రతిరథాయ నమః ఈశాయ నమః ఓం అమిత విక్రమాయ నమః కామనేత్రే నమః ఓం వీరాయ నమః ఓం సూరజనేశ్వరాయ నమః ఆత్మనే నమః ఓం త్రిలోకేశాయ నమః శివాయ నమః ఓం కేశిఘ్నే నమః హరే నమః ఓం వామదేవాయ నమః కాలాయ నమః ఓం కామిఘ్నే నమః కాంతాయ నమః ఓం కృతకమాయ నమః శుభ్రే నమః ఓం విష్ణవే నమః వీరాయ నమః ఓం అనంతాయ నమః ధ్యాయ నమః ఓం భంజనాయ నమః మన్యాయ నమః ఓం ధనుష్కృతే నమః బ్రహ్మణే నమః ఓం బ్రహ్మ వివర్ధనాయ నమః విదే నమః ఓం బ్రహ్మవిదాం శ్రేష్ఠాయ నమః బ్రహ్మణే నమః ఓం బ్రహ్మజ్ఞాయ నమః బ్రహ్మప్రియాయ నమః ఓం మహాకర్మాయ నమః కర్మిణే నమః ఓం మహాతేజాయ నమః మహాయగాయ నమః మహాకర్మరాయ నమః మహాయత్నే నమః ఓం మహాక్రతవే నమః అభిషే నమః ఓం మహాయజ్ఞాయ నమః ప్రియాయ నమః ఓం సూరభృతే నమః ప్రియాయ నమః ఓం స్థాత్రే నమః స్తోత్రాయ నమః ఓం స్థానవే నమః ప్రియాయ నమః ఓం పూర్ణాయ నమః విద్యాయ నమః ఓం పూర్ణయిదాం శ్రేష్ఠాయ నమః జ్ఞాయ నమః ఓం రణప్రియాయ నమః రామయాయ నమః ఓం పూరయిత్రే నమః దేవాయ నమః ఓం పుణ్యకీర్తయే నమః కీర్తికరాయ నమః ఓం అనామయాయ నమః సురేతసే నమః ఓం మనోజవాయ నమః వసుప్రదాయ నమః ఓం తీర్థకరాయ నమః వాసుదేవాయ నమః ఓం వాసుదేవాయ నమః హరే నమః ఓం వటువేషభృతే నమః మనసే నమః ఓం హవిషే నమః విజయ నమః ఓం సత్భేదవే నమః జయ నమః ఓం సత్తాయై నమః జయ నమః ఓం సత్పరాయణాయ నమః సేనాయ నమః ఓం యదుశ్రేష్ఠాయ నమః నివాసాయ నమః ఓం సుయామునాయ నమః భూతావాసాయ నమః ఓం వాసుదేవాయ నమః వాణిలయాయ నమః ఓం అకాంతాయ నమః ఓం అనలాయ నమః పదాయ నమః ఓం దర్పదాయ నమః తదయ నమః ఓం శ్రీధుర్ధరాయ నమః ఓం విశ్వమూర్తయే నమః మూర్తయే నమః ఓం దీప్తమూర్తయే నమః మూర్తిపదే నమః ఓం అనేకమూర్తయే నమః ఏక్తాయ నమః ఓం శీతమూర్తయే నమః నాయ నమః ఓం ఏకస్మై నమః ఏకస్మై నమః ఓం కస్మై నమః ఆయ నమః ఓం కస్మై నమః తస్మై నమః ఓం తస్మై నమః నాయ నమః ఓం లోకబంధవే నమః లోకనాథాయ నమః ఓం లోకేశ్వరాయ నమః భవాయ నమః ఓం చందనాంగగజినే నమః వరదాయ నమః ఓం హేమాంగాయ నమః నాగాయ నమః ఓం చందనదంగినే నమః వీరగ్నే నమః ఓం విషమాయ నమః శూన్యాయ నమః ఓం ధృతాశీషాయ నమః బలాయ నమః ఓం చలాయ నమః వాణినే నమః ఓం మానదాయ నమః జ్ఞాయ నమః ఓం లోకస్వామినే నమః లోకసే నమః ఓం సుభుజే నమః సదాయ నమః ఓం దుర్ధరాయ నమః వేసే నమః ఓం సుశిరాధాయ నమః రాధరాయ నమః ఓం సర్వశక్తిమూర్తయే నమః రుద్రాయ నమః ఓం తేజోవృషజే నమః వరదాయ నమః ఓం సర్వశాస్త్రభృతాంబరాయ నమః గ్రహాయ నమః ఓం నిగ్రహాయ నమః గ్రహాయ నమః ఓం వ్యగ్రాయ నమః సంగాయ నమః ఓం వైకస్మై నమః హృదయ నమః ఓం చతుర్వ్యూహాయ నమః మూర్తయే నమః ఓం చతుర్బాహవే నమః వేహాయ నమః ఓం చతుర్గదయే నమః ఆత్మనే నమః ఓం చతురాత్మనే నమః భావే నమః చతుర్వేదాయ ఓం దుర్లభాయ నమః ఓం దుర్గాయ నమః ఓం దురావాసాయ నమః ఓం దురారిఘ్నే నమః ఓం శుభాంగాయ నమః ఓం సుదంతవే నమః నాయ నమః ఓం ఇంద్రకర్మణే నమః కర్మణే నమః ఓం కృతకర్మణే నమః ఆగమాయ నమః ఓం ఉద్భవాయ నమః రాయ నమః ఓం సుందరాయ నమః రామాయ నమః ఓం సులోచనాయ నమః రాయ నమః ఓం వాజసనాయ నమః గినే నమః ఓం భృంగినే నమః రాయ నమః ఓం సర్వవిద్యయినే నమః రాయ నమః ఓం సువర్ణవిందవే నమః
ఓం అధోక్షజాయ నమః సర్వవాగీశ్వరాయ నమః ఓం మహాహృదాయ నమః మహాకర్తాయ నమః ఓం మహాభూతాయ నమః నిధయే నమః ఓం కుముదాయ నమః సుందరాయ నమః ఓం కుందాయ నమః సంజయాయ నమః ఓం పావనాయ నమః అనిలాయ నమః ఓం అమృతాంశయాయ నమః అమృతవృషే నమః ఓం సర్వజ్ఞాయ నమః సర్వతోముఖాయ నమః ఓం సులభాయ నమః సులభాయ నమః ఓం సిద్ధాయ నమః సుజితే నమః ఓం న్యాయగ్రోధాయ నమః ఉదామనాయ నమః ఓం న్యగ్రోధాయ నమః ఉదామనాయ నమః ఓం అశ్వత్థాయ నమః సూదరాయ నమః ఓం సహస్రార్చిషే నమః జిహ్వాయ నమః ఓం సప్తైధసే నమః వాహనాయ నమః ఓం అమూర్తయే నమః వాహనాయ నమః ఓం అచింత్యాయ నమః కృతే నమః ఓం భయనాశనాయ నమః ఓం బృహతే నమః సాయ నమః ఓం స్థూలాయ నమః ప్రదే నమః ఓం నిర్గుణాయ నమః హరే నమః ఓం అధృతాయ నమః సాయ నమః ఓం స్వాస్యాయ నమః సాయ నమః ఓం భారభృతే నమః ఓం గజిదాయ నమః వినే నమః ఓం యోగీశాయ నమః కామదాయ నమః ఓం ఆశ్రమాయ నమః నాయ నమః ఓం క్షమాయ నమః నాయ నమః ఓం భుజంగ వాయువాహనాయ నమః నాయ నమః ఓం వాయువాహన ధనుర్వేదాయ నమః నాయ నమః ఓం దమయిత్రయ నమః నాయ నమః ఓం అపరాజితాయ నమః ఓం నియంత్రే నమః నాయ నమః ఓం దమాయ నమః ఓం సర్వోపాస్యాయ నమః ఓం సత్యధర్మపరాయణాయ నమః ఓం సర్వస్య వారణాయ నమః యాహాయ నమః ఓం అర్హాయ నమః ఓం ప్రీతివర్ధనాయ నమః ఓం జ్యోతిషే నమః ఓం హతభుజే నమః ఓం విశ్వయే రవయే నమః రోచనాయ నమః ఓం సూర్యాయ నమః ఓం రవిలోచనాయ నమః ఓం అమిత విక్రమాయ నమః ఓం భోక్తవికే నమః ఓం భోక్త్రే నమః ఓం నైకజాయ నమః ఓం అనిర్విన్నాయ నమః ఓం లోకాధిష్ఠాయ నమః భూతాయ నమః ఓం అసనాయ నమః ఓం సనాతనతమాజే నమః విలాయ నమః ఓం గభయే నమః యాయ నమః ఓం అవ్యాత్మనే నమః ఓం స్వస్తిదాయ నమః ఓం స్వస్తికృతే నమః ఓం అరౌద్రయే నమః కుండలినే నమః ఓం చక్రినే నమః ఓం ఊర్జితశాసనాయ నమః ఓం శబ్దశహాయ నమః ఓం సర్వరీకరాయ నమః ఓం భేషలాయ నమః ఓం దక్షిణాయ నమః ఓం విద్వత్తనే నమః ఓం పుణ్యశ్రవణకీర్తనాయ నమః ఓం ఉత్కీర్తయే నమః ఓం పుష్పనాశనాయ నమః ఓం రక్తశ్యామకలాయ నమః ఓం రక్తం జీవనాయ నమః ఓం పర్యవస్థితాయ నమః రూపాయ నమః ఓం జితమన్మథయే నమః ఓం నిమిషే నమః ఓం భయావహాయ నమః ఓం విశ్వదాయ నమః ఓం లక్ష్మీపదజే నమః స్థిరాయ ఓం రుచిరాంగదజే నమః ఓం జన్మాదజే నమః భీమాయ నమః ఓం భీమపరాక్రమాయ నమః ఓం ధామ్నే నమః సహాసాయ నమః ఓం ప్రజాకరాయ నమః ఓం సత్పాథజాయ నమః ప్రాణదాయ నమః ఓం ప్రాణాయ నమః ఓం ప్రమాణాయ నమః ఓం ప్రాణముతే నమః జీవాయ నమః ఓం తత్వాయ నమః ఓం జన్మమృత్యుజరావ్యాసికాయ నమః ఆత్మనే నమః ఓం భోర్భువస్వస్తరవే నమః నారాయణ నమః ఓం తరారాయ నమః నమః ఓం సవిత్రే నమః దేవాదే నమః ఓం యజ్ఞనే నమః ఓం యజ్ఞపదయే నమః ఓం యజ్ఞంగాయ నమః ఓం యజ్ఞభూతే నమః ఓం యజ్ఞభుజే నమః ఓం నందినే నమః ఓం యజ్ఞవరాయ నమః ఓం యజ్ఞాంతవేద్యాయ నమః ఓం చక్రినే నమః ఓం అన్నదాయ నమః ఓం స్వయంజాతాయ నమః ఓం సామగాయనాయ నమః ఓం సృష్టే నమః ఓం పాపౌకనాశనాయ నమః ఓం
ఓం నందగినే నమః ఓం శ్రీ శార్ంగధన్వనే నమః ఓం శశాంగపానజే నమః ఓం అక్షోభ్యాయ నమః ఓం అచ్యుతాయ నమః ఓం గోవిందాయ నమః ఓం నారాయణాయ నమః ఓం గోవిందాయ నమః ఓం మధుసూదనాయ నమః ఓం వామనాయ నమః ఓం ఋషికేశాయ నమః ఓం దామోదరాయ నమః ఓం వాసుదేవాయ నమః ఓం అనిరుద్ధాయ నమః ఓం అధోక్షజాయ నమః ఓం ఉషాకపయే నమః ఓం వపుషే నమః ఓం నరసింహాయ నమః శ్రీ కార్తవీర్యార్జునస్వామినే నమః మహావిష్ణవే నమః నానావిధ పరిమళ పత్ర పుష్పాణి సమర్పయామి. ఓం కృతవీరసుతో రాజా సహస్రభుజమండనః అవతీర్ణో హరః సాక్షాత్ పాలయేత్ సకలం మమ. కార్తవీర్యార్జునో నామ రాజా బాహుః సహస్రవాన్ తస్య స్మరణమాత్రేణ గతం నష్టం చ లభ్యతే. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి. శ్రీ కార్తవీర్యార్జున స్వామినే నమః. సుగంధధూపం ఆఘ్రాపయామి. ధూపానంతరమాచమనీయం సమర్పయామి. కార్తవీర్యార్జునో నామ రాజా బాహుః సహస్రవాన్ తస్య స్మరణమాత్రేణ గతం నష్టం చ లభ్యతే. శ్రీ కార్తవీర్యార్జున స్వామినే నమః. ప్రత్యక్షదీపం దర్శయామి. ధూపదీపానంతరమాచమనీయం సమర్పయామి. భూర్భువస్సువః అమృతే అమృతోద్భవే అమృతేశ్వర అమృతవర్షణ అమృతం శ్రావయ శ్రావయ స్వాహా. అమృతం భవతో. శ్రీకార్తవీర్యార్జునస్వామినే నమః. నైవేద్యస్థానే భక్ష్య విశేషం నివేదయామి. ఆచమనీయం సమర్పయామి. సమస్తోపచారాన్ సమర్పయామి. ఓం దద్విష్ణో పరమం పదగం సదా పశ్యంతి సూరజః దివీవ చక్షురాదతం తద్విప్రాసో విపన్యవో జాగ్రవాగం శస్తమింధతే. విష్ణోర్యత్పరమం పదం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి. శ్రీ కార్తవీర్యార్జునస్వామినే నమః. శ్రీ మహావిష్ణవే నమః. సర్వేషాం మహాజనానాం నష్టద్రవ్యం సర్వం లాభకరత్వ సిద్ధ్యర్థే కర్పూరనీరాజనం దర్శయామి. ఆచమనీయం సమర్పయామి. దివ్యమంగళరక్షాన్ ధారయామి. ఓం హరా. యోపాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పశుమాన్ భవతి. చంద్రమావాపాం పుష్పం. శ్రీ కార్తవీర్యార్జునస్వామినే నమః. వేదోక్తమంత్రపుష్పాంజలిం స్వర్ణపుష్పాంజలిం చ సమర్పయామి. అనయా పూజయా హారాజ శ్రీ కార్తవీర్యార్జునస్వామినః ప్రీయతాం. ఓం తత్సత్. అగ్నిం ప్రజ్వలితం వందే జాతవేదం హుతాశనం సువర్ణవర్ణమమలం సమిద్ధం సర్వతోముఖం. వైశ్వానరాయ విద్మహే లాలీలాయ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. కరిష్యే. ఓం భూర్భువస్సువః స్వాహా. ప్రజాపతయే తన్నమమ. అస్మిన్ సర్వేషాం మహాజనానాం సంకల్పిత నష్టద్రవ్యం సర్వం లాభకరత్వ సిద్ధికరదేవతాం శ్రీ కార్తవీర్యార్జునస్వామినాం జపహోమ కర్మణి అస్మిన్ కుంభే బ్రహ్మాణం ఆవాహయామి. బ్రహ్మణే నమః. సకలారాధనైః సువర్జితం. ఆద్యపాత్రమాదాయ ఆద్యం విలాప్య. ఓం కృతవీరసుతో రాజా సహస్రభుజమండనః అవతీర్ణో హరః సాక్షాత్ పాలయేత్ సకలం మమ. కార్తవీర్యార్జునో నామ రాజా బాహుః సహస్రవాన్ తస్య స్మరణమాత్రేణ గతం నష్టం చ లభ్యతే. భూర్భువస్వరోం అస్మిన్ యజ్ఞాగ్నౌ శ్రీ కార్తవీర్యార్జునస్వామినం ధ్యాయామి. శ్రీ కార్తవీర్యార్జునస్వామినం ఆవాహయామి. ఆవాహిత శ్రీ కార్తవీర్యార్జునస్వామినే నమః. ఆసనా
पूजार्थं रत्नसिंहासनं कल्पयामि नमः स्वाहा पाद्यवीर्यार्जुन स्वामिने नमः पादयोः पाद्यं कल्पयामि नमः स्वाहा पाद्यवीर्यार्जुन स्वामिने नमः अर्घ्यं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः आचमनीयं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः मधुपर्गं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः शुद्धोदकस्नानं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः स्नानानन्तरमाचमनीयं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः दिव्यमङ्गलवस्त्रोत्तरीयं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः उपवीताभरणानि कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः गन्धकुङ्कुमाक्षतान् कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः पुष्पमालां कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः पुष्पैः पूजयामि ॐ श्री कार्तवीर्यार्जुन स्वामिने नमः पत्रपुष्पाणि समर्पयामि धूपं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः दीपं कल्पयामि नमः स्वाहा कार्तवीर्यार्जुन स्वामिने नमः अमृते अमृतोद्भवे अमृतेश्वर अमृतवर्षण अमृतं श्रावय श्रावय स्वाहा अमृतं भवतो श्री कार्तवीर्यार्जुन स्वामिने नमः नैवेद्यस्थाने नारङ्गफलमेकं निवेदयामि नमः स्वाहा आचमनीयं कल्पयामि नमः स्वाहा समस्तोपचारान् समर्पयामि ॐ कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते श्रीकार्तवीर्यार्जुन स्वामिने नमः कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम स्वाहा कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम स्वाहा कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम स्वाहा कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम स्वाहा द्विजार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम
कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कार्तवीर्यार्जुनोऽहरसहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कार्तवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो साक्षात् पालयेत् सकलं मम
कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं वा कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम स्वाहा कृतवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम
कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टजलभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टजलभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा सर्वत्र श्री कार्तवीर्यार्जुनस्वामिनः इदं नमः। ओम इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समोढमस्य भागं कृष्ण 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 कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गतन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः
अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डनः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कार्तवीर्यो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण गदन्नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम
कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कार्तवीरसो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरः साक्षात् पालयेत् सकलं मम कृतवीर्यार्जुनो नाम राजा बाहुः सहस्रवान् तस्य स्मरणमात्रेण कथं नष्टं च लभ्यते स्वाहा
कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गदण्डष्टं च लभ्यते स्वाहा कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरस्साक्षात् पालये सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहो सहस्रवान् तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरजः दिवि विदक्षुरा स्थितं तद्विप्रासो व्यपन्यवो जाग्रवाकं शस्तमिन्धते विष्णोर्यत्परमं पदकं स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि सर्वत्र श्री महाविष्णुरूपिणे कार्तवीर्यार्जुन स्वामिने नमः कार्तवीर्यार्जुन स्वामिनां परिपूर्ण प्रसादेन सर्वेषां महाजनानाम् अस्माकमपि एस्ट्रोवेड् इति नामाङ्कितस्य कार्यालयस्य च नष्टद्रव्यं सर्वं लाभकरत्वसिद्धिरस्तु श्रीकार्तवीर्यार्जुनः प्रीयताम् ओम तत्सत् अस्मिन् कर्मणि अविज्ञातप्रायश्चित्तं करिष्ये न आज्ञातं यदाज्ञातं तगुंशवेथेथा जुदग् स्वाहा अग्नयैदन्न मम पुरुषसंमितो यज्ञः यज्ञपुरुषसंमितः अग्नजुदस्य कल्पय तगुंशवेथेथा जुदग् स्वाहा अग्नयैदन्न मम यत्पाकत्रा मनसा तेन दक्षाना यज्ञस्य मन्वते मर्तासः अग्निष्टद्धोता आकृतिविद्विजानन् अग्नयैदन्न मम भू स्वाहा
भव स्वाहा आदवैदन्न मम शुभ स्वाहा सूर्यायेदन्न मम ओम भूर्भुवः स्वः स्वाहा अस्मिन् सर्वेषां महाजनानां संकल्पित नष्टद्रव्यं सर्वं लाभकरत्व सिद्धिकरदेवतां श्री कार्तवीर्यार्जुन स्वामिनां जपहोम कर्मणि मध्ये संभावित मंत्रलोप तंत्रलोप क्रियालोप आज्यलोप पदलोप न्यूनातिरिक्त विद्यपराध प्रायश्चित्तार्थं सर्वप्रायश्चित्ताहुतिं होष्यामि भूर्भुवस्सुवः स्वाहा प्रजापतये मम सर्वं श्री महाविष्णवे स्वाहा श्री महाविष्णवे मम रुद्राय पशुपतये स्वाहा रुद्राय पशुपतये मम अपवस्पृश्य अथ पूर्णाहुतिः ओम प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीदीना मदमिच्छन्ति वेदसः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये रुजं ब्राह्मं जनयन्तः देवा अग्रे सुदब्रुवन् यस्यैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसे भीषते लक्ष्मी च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाणा यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति ततोऽयं वै पूर्णाहुतिः देवदेवोत्तमाय देवता सार्वभौमाय अखिलाण्डकोटिब्रह्माण्डनायकाय पञ्चकृत्यपरायणाय परब्रह्मस्वरूपिणे महाविष्णुरूपिणे श्रीकार्तवीर्यार्जुनस्वामिने नमः गन्धपुष्पाक्षतकुङ्कुमफलताम्बूलसहितां महापूर्णाहुतिं समर्पयामि नमः स्वाहा सप्तते अग्ने समिधः सप्तजिह्वा सप्तर्षे सप्तधाम प्रयाणे सप्तहोत्रा सप्तधात्मा सप्तयोनिरावृणस्वाघृतेन स्वाहा अग्नजे सप्तवदे नमः आद्यपात्रर्वीं उत्तरतो निधाय प्रायश्चित्तं प्राणायामं कृष्ण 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 अजितेन्वमग्गस्थाः अनुमतेन्वमग्गस्थाः सरस्वतेन्वमग्गस्थाः देवसविदः प्रासावीः वरुणाय नमः ब्रह्मणे नमः सकलाराधनैस्वर्धितं कार्तवीर्यार्जुनस्वामिने नमः समस्तोपचारान् समर्पयामि ओम राजाधिराजाय प्रसह्यदाहिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः कृतवीरसुतो राजा सहस्रभुजमण्डलः अवतीर्णो हरसाक्षात् पालयेत् सकलं मम कार्तवीर्यार्जुनो नाम राजा बाहुसहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते श्रीकार्तवीर्यार्जुनस्वामिने नमः समस्तापराधक्षमापनार्थं नष्टद्रव्यं सर्वं लाभकरत्वसिद्ध्यर्थं कर्पूरनीराजनं दर्शयामि रक्षां धारयामि ॐ हरा योपां पुष्पं वेद पुष्पवान् प्रजावाहन् पशुमान् भवति इन्द्रमावापां पुष्पं पुष्पवान् प्रजावाहन् पशुमान् भवति श्रीकार्तवीर्यार्जुनस्वामिने नमः वेदोक्तमन्त्रपुष्पाञ्जलिं स्वर्णपुष्पाञ्जलिं च समर्पयामि अनेन दिव्यमङ्गलपूजनेन भगवान् सन्तुष्टः महाविष्णुरूप कार्तवीर्यार्जुनस्वामिनः प्रीयताम् ओम तत्सत् अस्मात् कुंभात् आवाहितं वरुणसहितं श्रीकार्तवीर्यार्जुनस्वामिनं यथास्थानं प्रतिष्ठापयामि। ओम भूर्भुवस्सुवो भूर्भुवस्सुवो भूर्भुवस्सुवः
देवास्तेन्द्रज्येष्ठा वरुणराजा नोधस्तात् चोपरिष्टात् नमः जोजप्रोक्षुदोषदे नमतः प्राचीनं प्रोक्षति यत्सञ्चितमाजेन प्रोक्षति तेन पूतस्तेन मे तेन प्रोक्षितः ॐ श्रियमेवावरुन्धे शीतेवाते पुनर्निवेद्याः क्षेमो वीराष्टस्य शीतो वातः क्षेममेवावरुन्धे आराजित श्रीकार्तवीर्यार्जुनस्वामिनां प्रसादेन सर्वेषां महाजनानां नष्टद्रव्यं सर्वं लाभकरत्वसिद्धिपूर्वकं धान्यं धनं पशुं बहुपुत्रला शतसंवत्सरं दीर्घमायुः